श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्रीरङ्गनाथसुप्रभातम्। अम्बोरुहानि विकसन्त्यरुणस्य भासा शक्रस्य दिग्भवति पाटलिता तथैव म्लाना भवत्युडुगणस्य रुचिर्जयत्वं श्रीरङ्गनाथ भगवन् तव सुप्रभातं। भृङ्गापतन्ति कुमुदानि विहाय पद्मे प्यार्तं रताङ्गमिथुनं समुपैति योगं रौतीह पक्षि परिषत् परितो जयत्वं श्रीरङ्गनाथ भगवन् तव सुप्रभातम्। उद्यान सद्यसु विहत्य सह प्रियाभिः नक्तं युवान उपयान्ति पुनर्गृहाणि चन्द्रो न भाति सह दीपगणैर्जयं त्वं श्रीरङ्गनाथ भगवन् तव सुप्रभातं। नक्तं प्रपासु पथिकाः सुखसुप्तिभाजो निद्रां विहाय परितः स्वपथान् प्रयान्ति श्रोयते निगमपाठरवो जयत्वं श्रीरङ्गनाथ भगवन् तव सुप्रभातं। विप्रागृहीत सकलोपकरा प्रयान्ति श्रानादिकर्मकरणाय कवेरकन्यां सङ्कल्पयन्ति वनिता वसतिर्जयत्वं श्रीरङ्गनाथ भगवन् तव सुप्रभातं। सह्याद्रिजापयसि चोषसि यायजूकाः श्रात्वाग्निहोत्रशरणे प्रणयन्ति वह्नीन् वीत्यां परिभ्रमति भक्तततिर्जयत्वं श्रीरङ्गनाथ भगवन् तव सुप्रभातं। गोवाजिहस्तिगणिकाः पुरतस्थितास्ते वीणाध्वनिः परिजना जलपूर्णकुम्भः सञ्चार्चकाश्च सकला इतरे जयत्वं श्रीरङ्गनाथ भगवन् तव सुप्रभातं। वेदान्तयुग्ममुभये विबुधाश्च सर्वे त्वां बोधयन्ति मुदिताः स्तुतिभिः प्रियाभिः उत्तिष्ठ शेषशयनादवतान् जयत्वं श्रीरङ्गनाथ भगवन् तव सुप्रभातम्। इति श्रीरङ्गनाथसुप्रभातं समाप्तम्।